रक्षेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आजम्यास्तं प्रक्षाल्य ॐ केशवाय स्वाहा, ॐ नारायणाय स्वाहा, ॐ माधवाय स्वाहा, ॐ गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, वृजीकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, सङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, निरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्तु भूतपिशाचाः एते भूमिपराकाः एतेषां ब्रह्मकर्म समारभे। अतः प्राणानायम्य ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरो। यजमानस्य उपात्तदुर्तक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थं शिवशम्भोराज्ञया प्रवृत्तमानस्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराकल्पे वैवस्वतं मन्दिरे कलयुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भारतखण्डे मेरोर्दक्षिणभागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योर्मध्यप्रदेशे श्रीविजयलक्ष्मीदेवता सन्निधौ वर्तमानव्यावहारिकचाद्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये स्वस्ति श्रीशोभकृत्नामसंवत्सरे उत्तरायणे शिशिर ऋतौ फाल्गुनमासे शुक्लपक्षे पौर्णम्यां शुभपन्निधितौ शुभवादरयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायामस्यां शुभतिथौ श्रीमान् श्रीमतगोत्रोद्भवस्य भृगुगोत्रोद्भवस्य वासुदेवानन्दकृष्णार्णः सम्पूर्ण आरोग्यदावलसिद्ध्यर्थं कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽक्षतर्वणः अङ्गैश्च चैताः सर्वे कलशां समाश्रिताः। गङ्गे च यमुने कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। अथ कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष देवं सम्प्रोक्ष आत्मानं च सम्प्रोक्ष। अक्षतं తీసుకు। ॐ ह्रीङ्काराजनगर्भितां नलसिकां सौक्लीङ्करां बिभ्रतीं सौवर्णां वरदारिणीं वसुधां दौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां षड्भूजितामुज्ज्वलां त्वां गौरीं त्रिपुरात्परात्पलकरां श्रीचक्रसञ्चारिणीं ॐ श्री विजयलक्ष्मीदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरत्नखचितहेमसिंहासनार्थे अक्षतान् समर्पयामि पादयोः वाद्यं पाद्यं समर्पयामि हस्तेषु अर्घ्यमर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि स्नपयामि स्नानम् आरभेत्। ॐ आपोहिष्ठामयो भुवस्तान ऊर्जे तथातनः महेरणाय तिष्ठते यो वश् आपो नियताजनः। ऊर्ध्वञ्जिगादुभेदसं अस्तु द्विपदे षञ्चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दजाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदैत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अपि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इध्मः शरद्धविः सप्तास्यासन्परिधयः त्रिःसप्त समिधः कृताः देवा यद्यज्ञं तन्वानाः अभद्नन् पुरुषं पशुं तै यज्ञं बर्हिषु प्रौक्षन् पुरुषं जातमग्रतः तेन देवा अजजन्त साध्यारुषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यं पशुगुस्तागश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात् सर्वहुतः रुचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्व अजायन्द मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णौ द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताध्यमुदा जहार चक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सदन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विततद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे ततब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणां तच्छय्योरावृणीमहे गातै यज्ञाय गातै यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं च तवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवतकः कीर्तिश्च मणिना सह प्रातर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिभासामलान् ज्येष्ठामलक्ष्मीर्नाजयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुरादर्शां नित्यपुष्टां करीजिनीं। ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमाशीमहि पशूनागुं रूपमन्यस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रुजन्तु स्निग्धानि चक्लीतवच मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मवावह आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावोदास्योस्वानविन्देयं पुरुषानहं मन्दीं वैरोचनीं कर्मफले दुष्टां देवीं शरणमहं प्रपद्ये तरति नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊष्यपृथ्वी बहुदान उर्वी भवतु गायतनयाजयोः विश्वामिनो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिवर्षी अग्ने अत्रिमन्मनसा गृणानोऽस्माकं बोध्यविदा तनूनाम् पृतनाजितगुन्धहमानमुग्रमग्निं परमात्सदस्तात् तनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रज्ञौषिकमीक्षो अध्वरेषु शनाच्च होतानव्यस्तदत्सीं स्वाञ्च आग्ने तनुवं विप्रजस्वास्मभ्यं जनो भगवाजदुत्वा गोभ्रजुष्टमहितो निषत्सन्दवेन्द्रविष्णोरनुदञ्जरेम नागस्य पृष्ठमभिसंवदानो वैष्णवीं लोक इहमादयन्त कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ भूमिर्भूम्नाद्योर्वरिणान्दाक्षं महित्वा उपस्थे देवेऽग्निमन्नागमन्नाध्यायादधे आयङ्गौ कृष्णिरक्रमीदतन्मातरं पुनः पितरं च प्रयन्तुवः त्रिपुंशद्धामविराजदिवाक्पतङ्गाय निष्क्रिये प्रत्यस्य वहत्युभिः अस्य प्राणादपानत्यन्तश्चरविरोचना यक्षन्महिरः यत्त्वा क्रुद्धः परोपमन्युना यतवश्च सुकल्पमग्ने तत्तव पुनस्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्मते आदित्या विश्वे तद्देवावदवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितृणागश्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यङ्गी महोधरणी महोत्यतिष्ठत् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी करति च इह वायुमती जलशयनी श्रियन्धराजा सुष्यन्तो परिमेदिनी भूपरिरत्सङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरः प्रचोदयात्। ोनामृतस्य गोपां पुण्यामस्याम् उपशृणोमि वाचं महीं देवीं विष्णुपत्नीमधूर्यां प्रतीचीमेनागुम् अभिजायजामः। त्रेधा विष्णुरुगायो विचक्रमे। महीन्दिवः पृथिवीमन्तरिक्षं तच्छ्रोणयदिष्टव इच्छमाना पुण्यदुष्लोकैयजमानाय गन्वतीं स्योना पृथिवी निवेशनी यच्छा नः शर्मदप्रथाः अदितिर्देवा गन्धर्वा मनुष्याः पितरो सुरास्ते जागं सर्वभूतानां माता मेदिनी महता महिषा पित्री गायत्री जगत्युर्वी बहुला विश्वा भूता कतमाकाया सत्येत्यमृतेति वतिष्ठः इक्षुशालियवसस्य फलाध्ये पारिजाततरुषोभिदमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गभुजोदरान्वितां इन्दीवराक्षीं नवजालिमञ्जरीं सुखं दधानं चरणं भजामहे। सक्तुमिव उना पुनन्दो यत्र धीरा मनसा वाचमक्रत अत्र सखा आजः सख्यानि जानदे भद्रैषां लक्ष्मीर्निहिता दिवाची। ॐ शान्ति शान्ति शान्तिः। ॐ यस्ते मन्यो विदद्वज्रसायकसः ओजः पुष्यति विश्वमानुजत् साख्यामदासमार्यन्त्वया आयुज्या सहस्कृतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरेवा सदेवा मन्युर्होता वर्णो जातवेदाः मन्युं विषैलते मानुषीर्याः पाहि नो मन्यो तपसा सदोषाः अभीहि मन्यो तपसस्तवीयान् तपसा युजा विजहिशत्रून् अमित्रः वृत्रः दस्युहा दविश्वावसून्याफलात्पन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयं भूर्भामो अभिमातिशाहः विश्वदर्शनिस्सहोत्सः आवानस्मात्सोजपृतनादुदेहि अभागस्सन्नपरेतो अस्मितवक्रत्वादविजस्य प्रचेतः तन्वामन्यो अक्रदर्जिराहं त्वादनूर्पदतेयायमेहि अयं ते अस्मुपमे सर्वान् प्रदेवीनः सहुरे विश्वधायः मन्यो वज्रन्नभिमामावहनापदत्योन्वृथभूध्यामे अभिप्रेहि दक्षिणतो भव मेधाः वृत्राणि जङ्घा बभूरि जुहोमि ते धरुणं मत्यो अग्रमुभा उभां दुःखतमा विभावः त्वया मन्यो सरथमारुचन्दो हर्षमानागो धृषितामरुत्वः तिक्मेशवायुधा संविशाना अभिप्रयन्तु नरो अग्निरोपाः अग्निरिव मन्योऽस्विषितः सहस्वदेनानीर्नस्तौरे भूत एति अत्वा यशत्रून् विभजस्ववेद ओजो विमानो विमृदो नुदस्व सहस्वमन्यो अभिमादिमस्मे रुजन् गृह्णन् प्रमृणन् प्रेहि शत्रून् उग्रं देवादो नन्दारुद्रे पतिवशं नयत एकदत्वम् एको बहूनामतिमन्यवीलितो विषं विषैयुधजेतं जिगाभि अकृत्तरत्वया आयुजा भजन्धुमन्दं घोरं विजयाय कुन्महे इते शकृतिङ्ग इवानवप्रवो ओस्माकं मन्यो अधिप भवेह प्रियं ते नाम सहुरे गृणीमसि विद्मातमुत्थय्यत बभूथ आभूत्यागहजामज्वराय कसहोऽभिपर्यभिभूत उत्तरम् तत्त्वा नो मन्यो सह मेध्येधिमः धनस्य पुरुहूत संसृजी संदृष्टं धनमुभयं समावृतमस्मभ्यं दत्त्वा वरुणश्च मन्युः। भियं दधाना हृदयेषु शत्रवः पराजितासो अपनिलयन्तां धन्वनाका धन्वना विन्दयेम धन्वना समरो जयेम धनुष्यस्त्रोरवकामं कृणोतु धन्वना सर्वा प्रदिशो जयेम। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात्। ॐ आपोषिष्ठामयो भुवस्तान ऊर्जे दधातः महेरणाय चक्षुषे सोमश्रुतमूर्तस्तस्य भार्यते हनः पृथिवीव मातरः तस्मा अरङ्गमामभोजशिक्षया यजिन्वथ आपो जनियदातनः। श्रीजयलक्ष्मीदेवताभ्यो नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। ॐ रात्रि व्यक्षदायते पुरुत्रा देव्या अक्षभिः विश्वा अधिश्रियोऽधिता ऊर्वप्र अमर्त्याधिपतो देव्यो उद्वदाः ज्योतिषा भादिते तमाः निरुस्वदा आरवस्कृतोषधं देव्याजति अपेदुभासते तमाः सा नो अध्ययस्य आपजं नितेया मन्न विक्ष्महि वृक्षेण वदतिं वजाः निग्रामासो अविक्षत निपद्वन्द्वो निपक्षिणाः निस्येनातत्सिदर्थिनाः यावया आवृत्या अमृतैः यवयस्ते नमो ऊर्ण्ये अथ नः सुतरा भव उपमापेऽपि शक्तमः कृष्णं व्यक्तमस्थिता उशरणेव जातय उपतेग इवाकरं वृणीष्वरुधिरद्दिवः रात्रिस्तोमन्नजिज्जुषे। ॐ शान्तिः शान्तिः शान्तिः। ॐ अहं रुद्रेभिर्वरुभिश्चराम्यहम् आदित्यैरुतविश्वदेवैः अहं मित्रावरुणोभाभिभर्म्यहमिन्द्राग्नि अहमश्विनोभा अहं सोममाहं गच्छारभूतमन्धवम् अहं दधामि द्रविणं हविष्मदे सुप्राव्ये यजमानाय तन्वते अहं राष्ट्री सङ्गमनी वसूनां चिकितुषी प्रथमा यज्ञियानां तां मां देवाव्यदधुः पुरुत्रा भूरिक्तात्रा भूर्या वेदयन्ति मजातो अन्नमत्तियो विपश्यति यः प्राणिति य ईं शृणोत्सुप्तम् अमन्दवो मान्दवुपक्षियन्ति श्रुतिश्रुतश्रद्धिवन्दे वदामि। अहमेव स्वयमिदं वदामि तुष्टं देवेभिरुतमानुषेभिः यं कामयेतन्दमुग्रं कृणोमिदं ब्रह्माणं तं ऋषिं तं सुमेधा अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवे अन्तवा अहं जनाय समुधं कृणोम्यहं पृथिवी आविवेश अहं दुवे वितरमस्य मूर्धन्मम योनिरत्व अन्तः समुद्रे ततो वितिष्ठे भुवनां विश्वो दामूं यां वश्वनोपसृजामि अहमेव वात इव प्रभाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैतावती महिना सम्बभूव। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। धूर्वदिदं धूर्वयं वयं धूर्वामः। लक्ष्मीदेवताभ्यो नमः। धूपमाग्रापयामि। साक्षात् प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। लक्ष्मीदेवताभ्यो नमः। आनन्दकर्पूरदिव्यमङ्गलनीराजनं दर्शयामि। नीराजनान्ते शुद्धाचमनीयं समर्पयामि। नमस्करोमि, रक्षाणि धारयामि। हर नमः पार्वतीपतये हर हर महादेव हर। ये एवं वेद योपामायतनं वेद आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। यो अग्नेरायतनं वेद आयतनवान् भवति। आपो वै अग्निरायतनम् आयतनवान् भवति। ये एवं वेद यो ओक्षणां प्रतिष्ठितां वेद प्रत्येव तिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तद्गुरो नमः। अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं ददावापो ज्योतिरमृतं ब्रह्मभूर्भुवस्सुवरोम्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे यत्पूजितं परिपूर्णं तदस्तु मे अनया ध्यानाभानादि षोडशोपचार पूज्या च भगवती सुप्रीता सुप्रसन्ना वरदा भवतु। एतत्फलं श्री परमेश्वर परमेश्वरार्पणमस्तु। सर्वेषां शान्तिः।